गीर्वाणैरत्यमानो दशमुखनिधनं कौशलेस्पृश्य शृङ्गे पुत्रीयामिष्टिमिष्ट्वा तदुषि दशरथस्मादृते पायसाघ्यं तद्भुक्त्या तत्पुरन्द्रेष्वपि तिसृषु समं जातगर्भात् सुजातो रामस्वं लक्ष्मणेन स्वयमत भरतेनापि शत्रुघ्ननाम्ना कोदण्डी कौशिकस्य क्रतुवरमवितं लक्ष्मणेनानुयातो यातो भूस्तातवाच मुनिकथितमनुद्वन्द्वशान्ताद्वकेदक नृणां त्राणाय बाणैः मुनिवचनबलात् ताटकां पाटयित्वा लब्ध्वा माजस्रजालं मुनिवनमगमो देव सिद्धाश्रमाख्यं मारीचं द्रावयित्वा मखशिरसि शरैः अन्यरक्षांसि निघ्नन्ने कल्यां कुर्वन्न कल्यां पतिपदरजसा प्राप्य वैदेहगेहं बिन्दानच्चान्द्रचूडं धनुः अनिवसुताम् इन्दिरामेव लब्ध्वा राज्यं प्रातिष्ठता स्वं त्रिभिरपि च समं भ्रातृवीरैः सदारैः आरुन्दाने रुषान्दे भृगुकुलतिलके सङ्क्रमय्य स्वतेजो याते यातोष्ययोध्यां सुखमिह निवसन्ने कान्तया कान्तमूर्ते शत्रुघ्नेनैकदातो गतवति भरते मातुलस्यादिवाथं तातारब्धेऽभिषेकः तव किल विगतः केकयादीशवपुत्र्या तातोक्त्या यातु कामो वनम् अनुजवधू संयुतश्चापदारः पौरानारुध्य मार्गे गुहनिलयगतः त्वं जटा चिरधारी नावासन्तीर्य गङ्गाम् अधिपतविपुनस्त्वं भरद्वाजमारात् नत्वा तद्वाक्यहेतोः अतिसुखमवसः चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रातिखिन्नं खलु भरतमुखात् स्वर्गयातं स्वतातं तप्तो दत्ताम्बु तस्मै निदधित भरते पादुकामेदिनीं च अत्रिं नत्वाथ गत्वा वनमतिविपुलं दण्डकं चण्डकायं हत्वा दैत्यं विरादं सुगतिमकलयच्छारुभोषारभङ्गीं नत्वा गत्स्यं समस्ता सरनिकरप्सपत्राकृतिं तापसेभ्यः प्रत्यश्रौषि प्रियैषि तदनु च मुनिना वैष्णवे दिव्यचापे प्रह्लादे चापि दत्ते पति पितृसुहृदं वीक्ष्य भूयो जटायुं मोदाद्गोदातटान्ते परिरमसि पुरा पञ्चवट्या वधूट्या प्राप्ताया शूर्पणख्या मदनजलधृते रक्तने निस्सगात्मा तां सौमित्रं विसृज्य प्रबलतमरुषा तेन निर्लूननासां दृष्ट्वा नामृष्टचित्तं करमभिपतितं दूषणं चत्रमूर्धं व्याहिंसि शासनारप्युत समधिकां दक्षतोष्मा सोदर्या प्रोक्तवाता विवशदशमुखादिष्टमारीचमाया सारङ्गं सारसाक्षात् स्पृहितमनुगताः प्रावदीर्बाणघातं तन्मायाक्रान्त निर्यापित भवदनुजां रावणस्तामहर्षीते तेनातोऽपि त्वमन्धः किमपि मुदमदाः तद्वतोऽल्पायलाभात् भूयस्तन्वीं विचिन्वन्ने अहृतदशमुख तद्वतु मद्वदेन युक्त्वा याते जटायो दिवमत सुहृदः प्रार्थनो प्रेतकार्यं गृह्णानं तं कबन्धं जगनित शबरीं प्रेक्ष्य पम्पातटे त्वं
सम्प्राप्तो वातसूनुं वृषमुतमुनिना पाहि पातालयेश नीतः सुग्रीवमैत्रीं तदनु हनुमता दुन्दुभे कायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलिवितयुगपते पत्रेण सप्तसालाने हत्वा सुग्रीवगाद्योतमतुलबलं वालिनं व्याजवृत्त्या वर्षावेलामनैषीः विरहतरलित त्वं मदङ्गाश्रमान्दे सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहितां वाहिनीतां रुक्षाणां वीक्ष दिक्षु धृतमतदयिता मार्गणा यावनं रां शान्तसन्तये शच्चाङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे गमार्गे कपिभिरपि तथा त्वत्प्रिया सप्रयासैः त्वद्वार्ता कर्णनोद्यत् गरुदुरुजव सम्पाति वाक्य प्रोत्तीर्णालोदिरन्धर्नगरी जनकजां वीक्ष्य दत्ताङ्गुलीयं प्रक्षुच्योद्यानमक्षक्षपणचणरणः सोढबन्धो दशास्यं दृष्ट्वा प्लिष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वं सुग्रीवाङ्गदाधि प्रबलकपिचमु चक्रविक्रान्तभूमि चक्रो विक्रम्य पारे जलधि निशिचरेन्द्रानुजा श्रियमाणः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन्ने प्रार्थना पार्थरोष प्रास्ताग्नेया सस्रजेजस्रस दुदधिगिरा लब्धवान् मध्यमार्गं कीशैराशान्त रोपाकृत गिरिनिकरैः सेतुमादाप्य यातून्यामध्ये दंष्टा नखशिखरशिला शालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्र वेगानागस्रबद्धः पतकपदिगरून् मारुतैर्मोचितो भूः सौवित्रिस्त्वत्र शक्ति प्रकृति गलदस सुर्वाद जानीत शैल घ्राणात् प्राणानुपेतो व्यकृत कुसृति श्लाघिनं मेघनादं मायाक्षोभेषु वैभीषणवचनहृत स्तम्भन कुम्भकर्णं स्तम्भात्रं कपितो वीतलमखिलचमु भक्षिणं व्यक्षिणोस्त्वं गृह्णन् जम्बारि सम्पेरितरथकवचो रावणेयाभियुध्नन्ने ब्रह्मास्त्रेणास्य भिन्दन्ने गलततिम् अलामग्निशुद्धां प्रगृह्णन्ने देवश्रेणीवरो जीवित परममृतैः अक्षतैरुक्षसङ्गैः लङ्गावत्रा च साकं निजनगरमगाः सप्रियपुष्पकेन सत्यं कर्तुमतार्जुनस्य च वरं तच्चक्तिमात्रा नतं ब्रह्मद्वेषी तथा किलं नृपकुलं हन्तुं च भूमेर्वरं सञ्जातो जमदग्नितो भृगुकुले त्वं रेणुकायां हरे रामो नाम तदात्मजेष्वरजः पित्रोरदा सम्मदं लब्धाम्नाय गणश्चतुर्दशवयाः गन्धर्वराजे मनाग आसक्तां किल मातरं प्रतिपितुः क्रोधाकुलस्याज्ञया तथा ज्ञातिगसोदरैः सममिमां चित्वा शान्तात् पितुः तेषां जीवनयोगमापितवरं माता च ते दाध्वराणि पित्रा मातृमुदेहे तवाकृत निर्यद्वेनोर्निजाताश्रमात् प्रस्थायात भृगो गिरा गिमहुरौ आराध्य गौरीपतिं
लब्ध्वा तत्परशुं तदुक्तदनुजच्छेदि महास्त्रादिकं प्राप्तो मित्रमताकृतव्रणमुनिं प्राप्यागमस्वाश्रमम् आकेटोपगतोऽर्जुनः सुरगवि सम्प्राप्तसम्पद्गणैः सत्पित्रा परिपूजितः पुरगतो दुर्मन्त्रिवाचा पुनः गाङ्क्रेतुं सचिवं न्ययुङ्क्तकुदिया तेनाभिरुन्दन्मुनि प्राणक्षेप सरोषगो हतचमो चक्रेण वत्सो हृतः शुक्रो जीविततातवाक्यललित चलित क्रोधोत शक्या समं विभ्रद्यात महोदरोपनिहितं चापं कुटारं शरण्ये आरूढा सह वाहयन्त्रकरतं माहिष्मति वा विशन्ये वाग्भिर्वत्समदा शुक्षिक्षितिपतो सम्प्रास्तुता शङ्करम् पुत्राणामयुतेन सप्तदशभिर्चाक्षौहिणीभिर्मका सेनानीभिरनेकमित्रनिवहैः व्याजृम्भिता योधनः सद्यस्तत्क कुठारबाणनिधलन्निःशेषसैन्योत्करो भीतिप्रधृतनष्टशिष्टतनयः त्वामापदेहयः लीलावारितनर्मदा जलवल लङ्केश गर्वापः श्रीमद्बाहुसहस्रमुक्तबहुशस्त्रास्त्रं निरन्तन्नमुं चक्रे त्वय्यत वैष्णवेऽपि विफले बुद्ध्वा हरिं त्वामुदा ध्यायन्तं चितदर्वदोषमवधीः सोगात्परं ते पदम् भूयो मर्षितहेहयात्मजगणै ताते हते रेणुकामाज्ञानां हृदयं निरीक्ष्य बहुशो घोरां प्रतिज्ञां वहन्ने ध्यानानीतरतायुस्तस्वमकृताः विप्रदृगक्षत्रियान् दिच्चक्रेषु कुटारयन् विशिकयन् निक्षत्रिया मोदिनीं तातो जीवनकुण्ड्रपालककुलं त्रिसप्तकृतो जयन् सन्दर्प्यात समन्दपञ्चकमहारक्तौ हृदोगे पितॄन् यज्ञेक्ष्वामपि काश्यपादिषु दिशन् साल्वेन युध्नन् पुनः कृष्णो मुं निगनित्यमीति समितो युद्धात् कुमारार्भवान् न्यस्यास्त्राणि महेन्द्रभूभृतितपस्तन्वन्मु पुनर्मर्जितां गोकर्णावधिसागरेण धरणिं दृष्ट्वा तितस्तापसैः ध्यातेश्वास धृतानलास्त्रचकितं सिन्धुं श्रुवक्षेपणास् उत्सार्यो धृतकेरलो भृगुपते वाते संरक्ष माम्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।